कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। प्रियाः सुरभारती समुपासकाः श्रोतारः, संस्कृत साप्ताहिक्याः सुविशिष्टेऽस्मिन् जन्माष्टमी परके अंके भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। श्रव्यपत्रिकायाः अंकमेतम् आदाय उपस्थितोऽस्मि अहं दिव्यानन्द झाः। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः। अतः भगवतः श्रीकृष्णस्य वचनामृतम् आदाय भवतां समक्षम् उपस्थितास्ति सुभाषित प्रभागे मम सहयोगिनी ऋचा झा। सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। अर्थात सुख और दुख, लाभ और हानि तथा जय और पराजय को समान समझकर फिर युद्ध के लिए तत्पर हो जाओ। इस प्रकार युद्ध करने से तुम्हें पाप नहीं लगेगा। अतः मनुष्य को फल की इच्छा किए बिना अपने कर्तव्य का पालन करना चाहिए। प्रियाः श्रोतारः, सम्प्रति सरामः प्रसंग प्रभागं प्रति, यत्र अद्य सुमधुरं गोपीगीतं प्रस्तौति मम सहयोगी जतिन शर्मा। जयति तेऽधिकम् जन्मना व्रजः श्रयत इन्दिरा शाश्वतत्र हि दयितदृश्यता दीक्षुतावकः त्वयि धृता सवः त्वां विचिन्वते शरदुदाशये साधुजातसत् सरसिजोदरा श्रीमुषादृशा सुरतनाथ ते शुल्कदासिका वरदनिघ्नतो नेह किं वधः जयति तेऽधिकम् जन्मना व्रजः श्रयत इन्दिरा शाश्वतत्र हि। अयि जागरूकाः श्रोतारः, जागतिक घटनाः ज्ञातुं सम्प्रति चलामः वार्ता प्रभागं प्रति। अद्य साप्ताहिक वैश्विक वार्ताः प्रस्तौति अस्मदीया सहयोगिनी मुदिता वेतालः। प्रधानमन्त्रिणा नरेन्द्र मोदिना सोमवासरे नवदिल्ल्याः बाबा खड़क सिंह मार्गे संसद सदस्यानां कृते नवनिर्मितानां 84,100 संख्यकानां टाइप 7 इत्येवं प्रकारकाणाम् आवासानाम् उद्घाटनं कृतम्। अत्रावसरे श्रीमोदी अवदत् यत् 21 शताब्द्याः भारतं विकासाय उत्सुकं स्वस्य कर्तव्यानां प्रति संवेदनशीलं च अस्ति। केन्द्रीय राजमार्ग परिवहन मंत्री नितिन गडकरी अवदत् यत् यदि जैव ईन्धनानां हरित हाइड्रोजन इत्यस्य च उत्पादनम् उपयोगं च वर्धते तर्हि भारतम् ऊर्जा निर्यातं कुर्वन् देशः भवितुम् अर्हति। विदेश मन्त्रालयस्य प्रवक्ता रणधीर जयस्वालः एकस्मिन् वक्तव्ये उक्तवान् यत् पाकिस्तानस्य सेनाप्रमुखस्य असीम मुनिरेत्यस्य संभाव्य परमाणु समाह्वान विषये कृता टिप्पणी भारतेन निन्द्यते।
ऑस्ट्रेलिया देशस्य प्रधानमन्त्रिणा एन्थनी अल्बानीस् इत्यनेन घोषितं यत् सितम्बर मासे संयुक्तराष्ट्रसङ्घस्य महासभायाः 80तमे सत्रे ऑस्ट्रेलिया देशः फिलिस्तीन राज्यम् औपचारिकरूपेण मान्यतां प्रदास्यति, येन राष्ट्रस्य विदेशनीतौ महत्वपूर्णं परिवर्तनम् अभवत्। चीनदेशस्य चेङ्गडू इत्यत्र विश्वक्रीडासु वुशु क्रीडायां भारतस्य नम्रता बत्रा इत्यनया क्रीडिकया प्रथमवारं पदकं प्राप्य इतिहासः विनिर्मितः। अवधेयं यत् नम्रता बत्रा अस्याः क्रीडायाः अन्तिमचक्रे रजतपदकं प्राप्तवती। अयि मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कारप्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते राष्ट्रपति पुरस्कारेण सभाजिताः दिल्ली संस्कृत अकादम्याः अध्यक्षचराः श्री कृष्ण सेमवाल महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुरेश चन्द शर्मणा साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति श्री सेमवाल वराणां विचारान्। राष्ट्रपति पुरस्कारेण सभाजितः कविरत्न उपाधिना विभूषितः संस्कृताधिकारी दिल्ली संस्कृत अकादम्याः पूर्व सचिवः पूर्वाध्यक्षश्च उत्तराखण्ड संस्कृत अकादम्याः उपाध्यक्षः आचार्याः श्रीकृष्ण सेमवाल महाभागाः अद्य अस्माभिः सह आकाशवाण्याम् अतिथिरूपेण समुपस्थिताः सन्ति। अहं सुरेश चन्द शर्मा मान्यवर्याणाम् अभिनन्दनवचोभिः स्वागतं करोमि। धन्यवादः। मान्यवर्याः, भवद्भिः बहुविध सेवाभिः संस्कृतभाषायाः प्रचारः प्रसारः विहितः। एतत् पक्षमाधृत्य भवद्भिः विहितानां सेवाकार्याणां विषये अस्माकं श्रोतारः ज्ञातुमिच्छामः। मया संस्कृतक्षेत्रे सर्वविध कार्यक्रमाणां समायोजनं स्वजीवने कृतं। तत्र यदा अहं अध्यापकः आसं तदा मया एका पाठ्यपुस्तक परियोजना दिल्ली सर्वकार पक्षतः आयोजिता आसन्। तस्यां परियोजनायाम् अहम् एकः कार्यकर्ता आसम्। तत्र पाठ्यपुस्तक रहित परियोजनाया सञ्चालनं तत्र भवति स्म। विना पुस्तकेन तत्र छात्रान् संस्कृतं पाठयामि। तत्र सर्वे छात्राः संस्कृत भाषायां वदन्ति, संस्कृत भाषायाम् एव लिखन्ति, संस्कृत भाषायामेव सर्वं कार्यम् आचरन्ति स्म। इतः परं यस्य प्रचारः प्रसारः तदा सम्यक् प्रकारेण अभवत्। तदनन्तरं मया संस्कृत क्षेत्रे ये संस्कृत विद्यालयाः अत्र देहल्याम् आसन् तेषां संशोधनं परिमार्जनम् अतीव सुष्ठु प्रकारेण कृतम्। तदनन्तरम् अहं संस्कृत अकादम्याः सचिवेन कार्यं कृतं तत्र अलम्। बहुशोभनम्। संस्कृत सेवा परकेण राष्ट्रपति पुरस्कारेण सभाजिते सति कीदृशः अनुभवः? आचार्य, अस्माकं श्रोतारः श्रोतुम् उत्सुकाः सन्ति। अहं संस्कृतस्य कार्यकर्ता अस्मि, तर्हि पुरस्काराणां विषये अस्माकम् अधिका जिज्ञासा न वर्तते। मया कुत्रापि प्रयासोऽपि न कृतः। एतत्तु दैवयोगेन मया अधिगतः, परन्तु पुरस्कारं प्रति मदीया तादृशी जिज्ञासा न वर्तते। कार्यं प्रति तु वर्तते। अतीव निष्ठया, स्नेहेन, सद्भावेन, परिश्रमेण मया संस्कृतस्य सेवा बहुकालपर्यन्तं कृतं, परं तत्र पुरस्कारस्य उत्सुकता मम हृदये कदापि नासन्। आचार्य, भवद्भिः नैकासु संस्थासु पूर्ण सेवा समर्पण भावेन संस्कृत सेवा कृता। तदनुभव विषयेऽपि भवद्भिः ज्ञान प्रकाशः। संस्कृतस्य विविधासु संस्थासु मया कार्यं कृतम्। अध्यापक रूपेण, प्रशासक रूपेण, सामान्य रूपेण अपि संस्कृतस्य क्षेत्रे मया कार्यं कृतं। तत्र बहवः अनुभवाः सन्ति। अनेकेषु विद्यालयेषु निरीक्षणार्थं मया गमनं कृतं। तत्र संस्कृतस्य कीदृशाः विद्यालयाः सन्ति, भारतवर्षस्य सर्वेषु क्षेत्रेषु मया एते विद्यालयाः अवलोकिताः। तत्र संस्कृतस्य सम्यक् प्रचार प्रसारस्तु इदानीमपि न दृश्यते, तदापि केचित् विद्यालयास्तु सन्ति, इदानीमपि सन्ति, पुरापि सन्ति। तत्र संस्कृतस्य सम्यक् रूपेण अध्ययनम् अध्यापनं भवति।
अध्यापकाः अपि अतीव प्रवीणाः सन्ति, परं भारतवर्षस्य विभिन्नेषु प्रदेशेषु मया गमने कृते तत्र संस्कृतस्य समीचीना स्थितिः कुत्रापि न दरीदृश्यते। आचार्य सम्प्रति संस्कृतानुरागिणः विद्वांसः अध्येतारश्च भवज्जीवनयात्रया प्रेरिताः सन्ति। तेभ्यः सर्वेभ्यः संस्कृतानुरागिभ्यः भवश्रीमुखेन प्रेरकाशीर्वतांसि। अहं तु वदामि, ये जनाः यत्र यत्र संस्कृतस्य सेवायां तत्पराः सन्ति, यदि ते निष्ठया श्रद्धया स्नेहेन संस्कृतस्य कार्यं करिष्यन्ति, निश्चयेन संस्कृतस्य प्रचारः प्रसारः भविष्यति, संस्कृतस्य संरक्षणं भविष्यति, संस्कृतस्य प्रचारो प्रसारो भविष्यति, परं तत्र निष्ठा आवश्यकी वर्तते। बहुधा दरीदृश्यते, सर्वे निष्ठया कार्यं न कुर्वन्ति, तर्हि संस्कृतं प्रति छात्राणाम् अभिरुचिर् न भवति, इदानीमपि न भवति। विद्यालयेषु दरीदृश्यते, अध्यापकाः निष्ठया न पाठयन्ति, ते संस्कृतं स्वतः एव वदन्ति, तेन संस्कृतं किं भविष्यति इति तु न वर्तते। संस्कृतेन सर्वं भवितुं शक्यते। अहं सर्वान् अध्यापकान् प्रार्थयामि, निष्ठया पाठयन्तु। यदि अत्र संस्कृतस्य क्षेत्रे ते योग्याः छात्राः भवन्ति, ते छात्राः सर्वत्र गन्तुं शक्याः भवन्ति स्म। मदीय विचारः वर्तते, परं निष्ठया कार्यं यदि सर्वे संस्कृतस्य अध्यापकाः संस्कृतानुरागिणः कुर्वन्ति, तर्हि संस्कृतस्य संरक्षणम् अपि भवितुं शक्यते। संस्कृते ये विषयाः सन्ति, तेषां विषयाणाम् अध्ययनम् अध्यापनम् अपि भवितुं शक्यते। बहुशोभनम्। आचार्य, सम्प्रति वयं ज्ञातुमिच्छामः यत् संस्कृत भाषया केन प्रकारेण छात्राः अध्येतारश्च जीवने सफलाः भवितुं शक्यन्ते। मया तु स्वकीय अध्यापन काले एका परियोजना दिल्ली सर्वकारेण सञ्चालिता। तत्र पाठ्यपुस्तक रहितं संस्कृतं पाठयितुं वयं तत्र सर्वे अध्यापकाः कार्यरताः अभवन्। परं केवलं 10 विद्यालयाः तत्र चयनिताः। तत्र सर्वे छात्राः संस्कृतं वदन्ति, संस्कृतेन वार्तालापं कुर्वन्ति, ते संस्कृतस्य योग्याः भवन्ति। योग्ये सति यः कोऽपि छात्रः स्यात्, योऽपि जनः स्यात्, सः सर्वत्र सर्वेषु विभागेषु आजीविकार्थं गन्तुं शक्नोति, आजीविकां कर्तुं शक्नोति। अत्र कोऽपि प्रतिबन्धः न वर्तते। अनेन छात्रेण संस्कृतं पठितम् अयम् अस्य विषयस्य कृते योग्यः न वर्तते। कुत्रापि गन्तुं संस्कृतस्य छात्रः आजीविकार्थं गन्तुं शक्नोति। मया विचारः वर्तते, तत्र बचेन्द्रीपालः सा प्रसिद्धा पर्वतारोही, सा तु संस्कृतस्य छात्रा आसीत्। तया संस्कृतविषयम् अवलम्ब्य MA परीक्षा उत्तीर्णा कृता। तत्र दूरदर्शने चलच्चित्रक्षेत्रे सर्वत्र संस्कृतस्य जनाः गच्छन्ति, पुरा गता इदानीमपि गच्छन्ति। कुत्रापि संस्कृतस्य छात्राः आजीविकार्थं गन्तुं शक्नोति, कोई प्रतिबन्धः न वर्तते। भवद्भिः अद्य अस्माकं श्रोतृभ्यः ज्ञानगङ्गायाः प्रवाहो कृतः। हृदयान्तस्थभावेन भवद्भ्यः बहु धन्यवादाः, सादरं प्रणामाः। धन्यवादः। आचार्याणां श्रीकृष्ण सेमवाल महाभागानां वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृतप्रेमिणः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति सुषमा कुमारी। हाजीपुर पटनायां राजकीय संस्कृत महाविद्यालये कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य अंगीभूत स्नातकोत्तर एकांशेन मानव जीवन में योग की आवश्यकता इति विषयम् आलक्ष्य एक दिवसीया विशिष्टा व्याख्यानमाला ऑनलाइन ऑफलाइन माध्यमेन आयोजिता। जुलाई मासे 18 दिनाङ्के ब्रह्म गायत्री रहस्यम् इति विषयम् आलक्ष्य जयपुरे राजस्थाने ज्योतिष वेद वेदांग संस्कृत संस्थाने एकं विशिष्टं व्याख्यानं विहितम्।
राजस्थाने भारतीय दार्शनिक अनुसंधान परिषदा अमेठी संस्थान द्वारा सितंबर मासे 8 दिनांकतः 14 दिनांकपर्यन्तं वाल्मीकि रामायण विषयम् आलक्ष्य 7 दिवसीया राष्ट्रीय कार्यशाला समायोजिता। संस्कृत भारती हिमाचल प्रदेश न्यासस्य संयुक्त तत्त्वावधाने 10 दिवसीय प्रशिक्षण कार्यक्रमः जिला परिषदः उपाध्यक्षेण दीपं प्रज्वाल्य शुभारम्भितः। अयि रसिकाः श्रोतारः, जानीमो वयं यद् बालाः कथासु गीतेषु च भवन्ति कियन्तः रुचिमन्तः। तर्हि आगच्छन्तु एहि शृणुमः बालमनोवल्लरी प्रभागे श्रीकृष्णकथाम् एकां। तां च रुचिकरशैल्या प्रस्तौति पुरुषोत्तम शर्मा। बालाः आगच्छन्तु, अद्य बालकृष्णस्य लीलाविषयकां कथां ज्ञास्यामः। एकदा बालकृष्णः स्वभातृबलेन सह उद्याने फलं जम्बूनि च सिञ्चवन् आसीत्। यतः कृष्णः अद्यापि बालः आसीत्, सः वृक्षान् न प्राप्नोत्। अतः भूमेः मृत्तिकां गृहीत्वा मुखे अपूरयत्। अन्यबालकाः एतद् दृष्ट्वा तस्य मातरम् अकथयन्। यशोदा तत्र धावित्वा आगत्य कृष्णं प्रपृच्छ, किं त्वं मृत्तिका भुक्तवान् इति। कृष्णः शिरसा न इति सूचितवान्। यशोदा तं मुखम् उद्घाटयितुम् उक्तवती, किन्तु सः भयभीतः सन् उद्घाटयितुं न अङ्गीकृतवान्। तदा माता कोपेन तं निरूप्य अवलोकयामास। तदा सः मुखम् उद्घाटितवान्। यदा यशोदा मुखे अपश्यत्, तदा मृत्तिकायाः स्थाने सम्पूर्णं ब्रह्माण्डं दृष्टवती। ताराः, आकाशः, पर्वताः, सागरश्च। सा विस्मयाविष्टा अभवत्। कृष्णः स्मितमुखः स्थितवान्। तदा यशोदा अवगच्छत्, एषः न साधारणः बालकः, स्वयं भगवान् एव। अतः मातुः वचनं सर्वदा पालनीयं, कदापि मिथ्या न वदनीयम्। धन्यवादाः। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतं, यत्र मम सहयोगी ललित मोहन तिवारी प्रस्तौति श्रीकृष्णपरकं भाषात्रयसङ्गमम्। प्रथमं वाक्यम् अस्ति, श्रीकृष्ण जन्माष्टमी प्रतिवर्षं भाद्रपद मासस्य अष्टम्यां तिथौ आयोज्यते। पहला वाक्य है, श्रीकृष्ण जन्माष्टमी हर वर्ष भाद्रपद मास की अष्टमी तिथि को मनाई जाती है। एल्ला वर्षवुम भाद्रपद मासतिल्ले एट्टम दिवसमानु श्रीकृष्ण जन्माष्टमी आघोषिकुन्नातु। द्वितीयं वाक्यम् अस्ति, अस्मिन् दिवसे भक्ताः उपवासं श्रीकृष्णस्य पूजनं च कुर्वन्ति। दूसरा वाक्य है, इस दिन भक्त उपवास रखते हैं और श्री कृष्ण की पूजा करते हैं। ई दिवसम भक्तर श्री कृष्ण भगवाने आराध्य युगयम ऐश्वर्यंगल निर्णान आई व्रतम अनुष्ठानम चेय्यरुंड। तृतीयं वाक्यम् अस्ति, रात्रौ जन्मोत्सवस्य आयोजनं भवति। तीसरा वाक्य है, रात के समय जन्मोत्सव का आयोजन होता है। अन्य दिवसम रात्रिल कृष्ण भगवान दे वेश विधान गल ओड़े कोश यात्रा गल नड़ता रौंड। चतुर्थं वाक्यम् अस्ति, धर्म संस्थापनाय अधर्मनाशाय च भगवतः श्रीकृष्णस्य प्राकट्यम् अभवत्। चौथा वाक्य है, भगवान श्री कृष्ण का जन्म अधर्म के नाश और धर्म की स्थापना के लिए हुआ था। श्री कृष्णन्दे जन्मोद्देशं भूमिल अधर्मते नशिपिच्च धर्मथे पुनस्था विक्युया एन्नदान। श्री कृष्णः भगवान् स्वयम्। प्रियाः श्रोतारः, भवद्भिः सह संवादप्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृतसाप्ताहिकीति कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल् सङ्केतः अस्ति nsdsanskrit@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्। जयतु संस्कृतं, जयतु भारतम्।